विज्ञातव्यमिदं सत्यं सत्सङ्गस्य हि लक्षणम् कुर्वन्नेवं विधं दिव्यं सत्सङ्गं स्यात् सुखी जनः विज्ञातव्यमिदं सत्यं सत्सङ्गस्य हि लक्षणम् विज्ञातव्यमिदं सत्यं सत्सङ्गस्य हि लक्षणम् विज्ञातव्यमिदं सत्यं सत्सङ्गस्य हि लक्षणम् कुर्वन्नेवं विधं दिव्यं सत्सङ्गं स्यात् सुखी जनः कुर्वन्नेवं विधं दिव्यं सत्सङ्गं स्यात् सुखी जनः कुर्वन्नेवं विधं दिव्यं सत्सङ्गं स्यात् सुखी जनः विज्ञातव्यमिदं सत्यं सत्सङ्गस्य हि लक्षणम् कुर्वन्नेवं विधं दिव्यं सत्सङ्गं स्यात् सुखी जनः विज्ञातव्यमिदं सत्यं सत्सङ्गस्य हि लक्षणम् कुर्वन्नेवं विधं दिव्यं सत्सङ्गं स्यात् सुखी जनः विज्ञातव्यमिदं सत्यं सत्सङ्गस्य हि लक्षणम् कुर्वन्नेवं विधं दिव्यं सत्सङ्गं स्यात् सुखी जनः विज्ञातव्यमिदं सत्यं सत्सङ्गस्य हि लक्षणम् कुर्वन्नेवं विधं दिव्यं सत्सङ्गं स्यात् सुखी जनः विज्ञातव्यमिदं सत्यं सत्सङ्गस्य हि लक्षणम् कुर्वन्नेवं विधं दिव्यं सत्सङ्गं स्यात् सुखी जनः